एकत्रिंशत् दशकं 31 बलिदर्प उच्छेदः। प्रीत्या दैत्यः तव तनुमहः प्रेक्षणात् सर्वथापि त्वामाराध्यन् अजितरचयन् अञ्जलिं सञ्जगाद। मत्तः किं ते समभिलषितं विप्रसूनो वद त्वं व्यक्तं भक्तं भवनमवनीं वा अपि सर्वं प्रदास्ये। तामक्षीणां बलिगिरमुपकर्ण्य कारुण्यपूर्णोऽपि अस्योत्सेकं शमयितुमना दैत्यवंशं प्रशंसन् भूमिं पादत्रयपरिमितां प्रार्थयामासितत्वं सर्वं देहीति तु निगदिते कस्य हास्यं न वा स्यात्। विश्वेशं मां त्रिपदमिह किं याचसे बालिशस्त्वं सर्वां भूमिं वृणु किममुनीति आलपत्वां सदृप्यन्। यस्मादर्पात् त्रिपदपरिपूर्त्य क्षमः क्षेपवादान् बन्धं चासावगमत् अतदर्होऽपि गाढोपशान्त्यै। पादत्रय्या यदि न मुदितः विष्टपैर्नापि तुष्येत् इत्युक्तेऽस्मिन् वरद भवते दातुकामेऽथ तोयम्। दैत्याचार्यः तव खलु परीक्षार्थिनः प्रेरणार्थं मामादेयं हरिरयमिति व्यक्तमेवा बभाषे। याचत्येवं यदि स भगवान् पूर्णकामोऽस्मि सोऽहं दास्याम्येव स्थिरमिति वदन् काव्यशब्दोऽपि दैत्यः विन्ध्यावल्या निजदयितया दत्तपाद्याय तुभ्यं चित्रं चित्रं सकलमपि स प्रार्पयत्तोयपूर्वम्। निस्सन्देहं धितिकुलपतौ त्वय्यशेषार्पणं तत् व्यातन्वाणी मुमुचुः ऋषयः सामराः पुष्पवर्षं। दिव्यं रूपं तव च तदिदं पश्यतां विश्वभाजाम् उच्चैरुच्चैरवृधत् अवधीकृत्य विश्वाण्डभाण्डम्। त्वत्पादाग्रं निजपदगतं पुण्डरीकोद्भवोऽसौ कुण्डीतो यैः असिचत् अपुनात् यज्जलं विश्वलोकान्। हर्षोत्कर्षात् सुबहुननृते खेचरैरुत्सवेऽस्मिन् भेरीं निघ्नन् भुवनमचरत् जाम्बवान् भक्तिशाली। तावद्दैत्याः त्वनुमतिमृते भर्तुरारब्धयुद्धाः देवोपेतैः भवदनुचरैः सङ्गता भङ्गमापन्। कालात्मायं वसति पुरतः यद्वशात् प्राग्जिता स्मः
किं वो युद्धैरिति बलिगिरा तेथ पातालमापुः पाशैर्बद्धं पतगपतिना दैत्यमुच्चैरवादीः तार्तीकं दिश मम पदं किं न विश्वेश्वरोऽसि पादं मूर्ध्नि प्रणय भगवन् इत्यकम्पं वदन्तं प्रह्लादस्तं स्वयमुपगतः मानयन् अस्तवीत्वाम् दर्पोचित्यै विहितमखिलं दैत्यसिद्धोऽसि पुण्यैः लोकस्तेस्तु त्रिदिव विजयी वासवत्वं च पश्चात् मत्सायुज्यं भज च पुनरिति अन्वगृह्णा बलिं तं विप्रैः सन्तानितमखवरः पाहि वातालयेश। ॐ श्री हरये नमः। सदा सर्वत्र गोविन्दनाम संकीर्तनं गोविन्द गोविन्द। नारायण अखिल गुरो भगवन् नमस्ते।